हरि ओं मनोजूजुगतामाजस्य बृहस्पतिजन्मविमन्दनोदरिष्टं जनिगुं समिमं ददातु विश्वे देवासह्यमादयन्तामों प्रतिष्ठां हृदयाय नमः। ॐ अबोधग्निः समिधा जनानां प्रतिथेनमिवायते मुखासंवा जौवायव प्रभयामुजिहानाः प्रभानवः ससदेनाकमचं सरसे स्वाहा। ॐ मूर्धानन्दिवोदतिं पृथिव्या वैश्वानरमृत आजादमग्निं मा कविगुं सम्राजमतिथिं जनानामासन्नापात्रञ्जनियन्तदेवाः। ॐ शिखायै भरमाणि ते परमणा साधयामि सोमस्वा राजां तेनानुवस्तां वा उरोर्भर्यो वरुणस्ते गणोतु जयन्तन्त्वानुदेवामदन्तु कवचाय। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पादो सम्बाहुभ्यां धमति सम्पतते द्यावा भूमि जनयन्ते वैगः नेत्रत्राय वषट्। ॐ मानस्तोके तनये मानायुक्मानो गोकुमानो स्वीकुरीरिकः मानो वीरानुर्भामिनो बधीर्यः विग्मन्तः सर्विद्वाहवामहि अस्त्राय फट्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं वसुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तादिस्तुममर्गणैर्व्याघ्रकीर्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्तं त्रिनेत्रं भगवती श्रीशां सदाशिवाय नमः। केदारेश्वराय नमः। हरि ओं गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहं जानि गर्भधमा त्वं जासि गर्भधामा। गायत्री दष्टुप्जगद्यदुष्टपङ्क्त्या बृहद्स्नेहागकुशोचिभिः संयन्तु त्वा द्विपदा जा चतुर्पदा स्त्रिपदा जा च षड्पदाः विच्छन्दा जा च सगन्धाः शोचिभिः संयन्तु त्वा सहस्तोमाः सहसन्दसावृतः सप्रमारिखयः सप्तदेव्याः पूर्वैखां पन्थामनुशरीरान्वालेभिरेरथियो नरस्मिन् जज्जागतो दूरमुदयति देवं तदशुद्धस्य तथैवेति दूरं गमन् ज्योतिकान् ज्योतिरेकन्दन्मे मनः शिवसङ्कल्पमस्तु। जेन कर्माणि पशोमने कृणोजन्ये कृणवन्ति विदधे कुधीराः जतपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यद्विज्ञानमुदचेतोतिष्ठज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं वा जेन धनस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन्निचः सामजजुगुंसि यस्मिन् प्रतिष्ठिता रत्नाभाविवाराः जश्मुश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वानिव जन्मनुख्यान्नेनीयते भीषुभिर्वा जिनैव हरे प्रतिष्ठं जलजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ मा सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वतिस्वतवात्यतिष्ठद्दशाङ्गुलं वा पुरुषैवेदिगुं सर्वं जड्भूतं जज्भाव्यं मामुतां तत्शेषानो जदन्नेनातिरोहति एतावानशिमरिमादो जायांश्च पूरुखापादो विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादो उदयत्पुरुखापादो शेहाभवत् पुनः ततो विग्मं विक्रामशासनानसनीयवि ततो विराट् जायत विराजो अधिपूरुखा स जातो अत्यरिचतवस्यात् भूमिमथो पुरः तस्मादन्या सर्वभूतः सम्प्रतं प्रगदाज्यं मा वसोस्तां सग्रीवायुव्यानारण्याग्राम्या सजै तस्मादन्या सर्वभूतरिचः सामान्यजन्यरे छन्दागुंसिजन्यरे तस्माद्यदु तस्माद् जायत तस्माद् स्वा जायन्त जे केशो भयादतः गावो हजन्यरे तस्माद् जाता अजावयः तं जन्यं वरैः प्रोक्षन् पुरुषं तेन देवाय अयजन्त साध्यार्घयस्य जद्गुरुखं प्रतिदो गतिदा विकल्पयन्ना मुखं किमस्यासीत् किं बाहु किमूरुपादाच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृताः ऊरु तदस्य चतुर्वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत सोताद्वायुः प्राणश्च मुखाग्निर्जायत
नाभ्यासीदन्तरिक्षं शीष्णोद्यौः समवर्ततावद्भ्यां भूमिदिशः सोता तथा लोकान् अकल्पयन्नाजलपुरुषेण विकादेवाजन्यमतनमतः वसन्तोषासीदाज्यं गिरिकुण्डमः शरदभिः सप्ताशासनपरिरेस्त्री सप्तसमितः कृताः देवा जद्यदन्तन्वानावदनन् पुरुषं वसुम्बाजतेन जन्यमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः ससन्दतपूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्प्रतः पृथग्येषा सविश्वकर्मणः समवर्तदाग्रे तस्य तष्टाविदधद्रूपमेतन्मतशदेवतमाजानमग्रे वेदाहमेदं पुरखं महान्तमादित्यवर्णं तमसः परस्ताद दमेव वेदित्वादिमतिमेति नान्यः वन्धा विद्यते यनाय प्रजापतिशरधिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास् तस्मिन् हतस्त्रभुवनानि विश्वाजो देवीभ्यादवधिजो देवानां पुरोहितः पूर्वजो देवीभ्यो जातो नमो रुचाय ब्राह्मैरुतं ब्राह्मञ्जलियन्तो देवाभ्यस्तदब्रुवन्न जस्त्वैवं ब्राह्मणो विद्यादश देवा सन्मसे श्रीशते लक्ष्मी च पत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रोगमशिनो व्यातं मा इष्णन्निखाणामुम्मयि खाणो सर्वलोकं मयि खाणो मा आसुः शिशानो वृखभुवन भीमो घनाघनः शोभणशनिघनैनां मा सङ्क्रन्दनो निमिक एकवीरः शतपुंसेनाजयत्साकमेन्द्रः सङ्क्रन्दनेनानिमुखेण जुष्णादुत्कारेण विदुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहद्वं जुदो नरैकवस्तेन विष्णा स्वैकवस्तैः शनिखं गिगिर्वशी सगुंशिष्टा सयुधेन्दो गणेन सगुंशिष्ट सोमबाबाहु सर्दुग्धन्वागतहिता विरस्ता बृहस्पति परिदीयारथेन रक्षोहा मित्रा उपवादमानः प्रभञ्जनसेनाः प्रमिळो जुदाजयन्नस्माकमेत्यवितारहानां मावलविन्यायस्तविरः प्रवीरः सहस्वान्वाजी स मानवग्रह अभिवीरो अभिसत्वासो जाजयत्रमिन्दरथमादिष्टुगोविता गोत्रविदङ्गोविदं वज्रबाहुञ्जयन्तमिन्द्रप्रमन्तमोजसाय मुगुंसजातानुवीरयन्मिन्दगुंसकायोऽनुसुगुम्रपद्वम्ब अभिगोत्राणि सहसागाः मानोदयो वीरः सतिमिन्दुरिन्दः दुष्टवनः पितनाकाढ्योऽस्माकगुंसेनावतुप्रेषु इन्द्रासा नेता बृहस्पति दक्षिणाजन्यः पुरहेतु सोमः देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्मा इन्द्रस्य विष्णुवरुणशिरा ज्ञादित्यानामरुताकुशर्दोग्रह्मा महामनसाम्भुवनच्यवानां घोघो देवानां जयतामुदस्तातोद्धिरकयमगवन्नायुधानुसत्नामामगानामनागुसि उद्वृत्तहन्बाजीनां बाजिनानुद्रथानां जयतां जन्तुघोघाः अस्माकमिन्द्रः समतैर्ध्वजे अस्माकं जायकवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्माकं देवावताहवे भुवमीहाञ्चित्तं प्रतिलोभयन्ति ग्रहाणागान्यपेपरेहि अविपरेहि निर्दर्शोकैरन्देनामित्रास्तमसा ससन्ताम्ब अवशिष्टा परावतसरब्बीर्ब्रह्मसपुंसिते गच्छामित्रान् प्रपदशमामीहां कञ्चनोचिकः प्रेता जयता नरेन्द्रो वः सरमजच्छतु उग्रावः सन्तु बाहो नादित्याजिता सथ अथौ जासेनामरुतः परेखामपीडन ओजसा स्मृतमाना ताङ्गुहत तमसा वभरतेन दधामीयन्योन्यन्न जानन्द जत्रबाणाः सम्पतन्ति कुमारा विशिखायव तन्न इन्दो बृहस्पतिरदितिः सर्वजच्छतु स्वाहा सर्वजच्छतु वरवाणि ते वरमणा चादयामि सोमस्वा राजामृतेनान्वस्तां माउरोर्पर्यो वरुणस्ते गणोतु जयन्तन्त्वानुदेवामनन्तु ॐ मा बिभ्राट् बृहत्पिबत सौम्यं मध्वायुर्दधदस्यवदा वविहुत्रं वविहुतं मा बातजूतो जो अभिरक्षतुत्पुनाविधाभोगपुरुदा विराजदीवृत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं माजेन पावकचक्षुषा पुरन्यन्तञ्जनाम् अनुत्वं वर्णपश्यसि देव्यावदुर्ज्वागतगुं रथेन सूर्यध्वजा मध्वाजन्निगुं समञ्जादेहितं प्रघ्नुतायं वेनुसुत्रं देवानां मातं प्रघ्नथा पूर्वथा विश्वथे मथा ज्येष्ठदादिं बर्हि कदगु सर्वदम्ब प्रतीचीनं प्रजनन्दो हसि धुनिमा सुञ्जयन्तमनुयासु वर्धसे भयं वेनस्तोद्रत्कृष्णिगर्भा ज्योतिर्जरायुरजसो विमानेवं वागुसङ्गमे सूर्यशिशुन्न विभ्रामिति भीरिहन्ति चित्रं देवानामुद्गादनीकं चक्षुरं मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्यात्मा जगदस्तस्तु घश्चानेडाभिर्विदधेषु सस्ति विश्वानरः सविता देव एतु अभिजथाज्वानो मत्स्यतानो विश्वं जगदभिविद्वे मनीघा जदद्यगच्यवृद्धन्नुदगा विसूर्य सर्वन्तदिन्दते वसे
तारणिर्विश्वधर सतो ज्योतिकृतचि सूर्या विसुमाभासिरोचनं मातसूर्यश्रेवद्मन्तन्महित्वं मध्यावर्तोर्वितद्गुं संयभारो जदीदयुक्तादितः सदस्थाद्राद्रात्रि वासस्तनुतैषमस्मै तन्मतृशिवरुणस्याभिचक्षे सूर्योरूपं करुणतेद्योरुपस्ति अनन्तमन्यद्युसजसभाजः कृष्णमन्यद्धरिदः संवरन्ति वनमहावशी सूर्यवडादित्य महावशी महस्ते सतो महिमा वनशरिद्दादेव महावशी वट्सूर्यशुभसा महावशी सत्रादेव महावशी मन्नादेवानां सूर्यः पुरोहितो विज्योतिरदा ब्रह्माश्रायं देवसूर्यं विश्वेदिन्दस्य भक्षता वसूनि जाते जन्मानमोजसा प्रतिभागन्नदीधिमा अद्यादेवाउदिता सूर्यस्य निर्गुंहसा प्रव्रता निरवद्यातः तन्नो मित्रो वरुणो वामहन्तामदितिः सिन्धुः पृथिवी दद्यौः आग्नेयं सावर्धमानो निवेशन्नमृतमृतं च हिरण्येन सविता रथेना देवो जातिभुवनानि पश्यन्न ॐ भूं भुवं स्वः ॐ मानमस्तेजमन्यवतो देहवे नमः वाभ्यां ददे नमः जाते दुःशिवातनोर्घोरा पापकासनीतया नस्तन्वासन्तमया गिरिशन्ता विजागसीः जामिकुं गिरिशन्तहस्ते विवर्खस्तवे शिवाङ्गिरिद्राङ्गुरुमाहि गुंसीः पुरुखं जगदा शिवेन वचसा त्वा गिरिशा चावदांसि यथा नः सर्वमिज्जगदे यक्षमुखं सुमना सदाद्यवो जदति वक्ता प्रथमोदयभ्यो विगवायो च सर्वाञ्जं वयं सर्वासु साधुधान्योधराजैः पराशुवासौजस्ताम्रो अरुणौ तपभ्रुः सुमङ्गलः जय जयनुगुं रुद्राविदो दिक्षु सिताः सहस्रशो वैखागुंहेडैमहि असोजो सर्पति नीलगिरिवो विलोहितः उदयनङ्गोपादिसन्नदसन्नुदहार्यः सदृष्टो मृडयादिनः नमोऽस्तु नीलगिरिवाय सहस्राक्षाय मे युगे यतो जयस्य सत्वानो हन्तेभ्यो करन्नमा प्रपञ्च धनुमनस्तमुभयोरार्ग्न्योर्जाम्ब जास्तते हस्तैखवापराधामगवो बभावज्जन् धनुः कपर्तिनो विशल्यो वाणमां भूतानि सन्नशिजाय खव आवरशनिगङ्गधि जाते हेतिम्मी निष्टमहस्ते बभूवते धनोदयास्मान् विश्वतस्तमक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् मृणक्तु विश्वतः अथो जयकुतिष्ठवारे अस्मन्निदेहितं मावदत्ति धनुष्टकुं सहस्राक्षसदे कृते निशीज सत्यानां मुखाशिवो नः सुमना भव नमस्त आयुधायानादताय धृष्णवेभाभ्यां तते नमो भाभ्यां तव धनवने मानो महन्तमुतमानोर्भकं मानो क्षन्तमुतमानो क्षितं मानो वदीहि पितरं मोदमातरं मानः प्रियास्तन्वो रुद्रदीरिका मानस्तो केतनय मान आयुष्मानो गोपमानो स्वीकुरीका मानो मीनानुर्भामिनो मदीर्यः विमन्दः सदमिद्वाहवामहे नमो हिरण्यबाह्वे सेनान्ये निशाञ्चपतये नमो नमो वक्षेभ्यो हरिकेशेभ्यः वसूनां पतये नमो नमः सत्यञ्जराय दुःखीमदेवतीनां पतये नमो नमो हरिकेशाय भवेदिने पुष्टानां पतये नमो नमो बबुलसाय व्याधिने नानां पतये नमो नमो भविष्यहिते जगतां पतये नमो नमो रुद्राय दत्तायने क्षेत्राणां पतये नमो नमः सूतायाहं जैवनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भवन्तये वारवस्कृताय फलीनां पतये नमो नमो मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोगाय क्रन्दय देवतीनां पतये नमो नमः कृष्णाय दयाधावने सत्त्वनां पतये नमो नमः सामानाय व्याधिनां पतये नमो नमो ओ निखङ्गणे ककुभायस्तेनानां पतये नमो नमो निचेदवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गणे कृतमते दष्कणानां पतये नमो नमः सर्कायभ्यो जिगागसद्भ्यो मस्तां पतये नमो नमो श्रीमद्भ्यो नतञ्चरद्भ्यो विकृन्तानां पतये नमः नमो श्रीघ्नेघ्निचराय गुलञ्जानां पतये नमो नमः इकुमद्भ्यो धनवायभ्यो च वो नमो नमः आतनमानेभ्यः विददानेभ्यश्च वो नमो नमः आयषद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपतिभ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिस्तद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो सपतिभ्यश्च वो नमो नमः आभ्याधिनीभ्यो विविदन्तीभ्यश्च वो नमो नमः उग्णामस्त्रिकुम्मतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो वृक्षेभ्यो वृषपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः शत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो ऋगेभ्यश्च वो नमः नमस्तक्षत्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो गादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः स्वनिभ्यो मृगेभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय जन्मः सर्वाय च पशुपतये जन्मो नीलगिरीवाय च शितिकण्ठाय च जन्मः कपर्दिने च विप्तकेशाय जन्मः
नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशयाय च शिविविष्टाय च नमो मीढुष्टमाय चैकुमते च नमो ऋषभाय च वामनाय च नमो बृहते च वर्खीयसे च नमो उद्दाय च समृते च नमो प्रियाय च प्रथमाय च नमः आसभेजाजिराय च नमो शीघ्राय च शीघ्राय च नमो ऊर्म्याय च वस्मन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वर्जाय च नमो मध्यमाय च वल्लभाय च नमो जगन्याय च पुण्याय च नमः सौभ्याय च प्रतिसज्जाय च नमो जाम्याय च सेम्याय च नमः श्लोक्याय च वसान्याय च नमो उर्वर्ज्याय च खल्याय च नमो मन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुकेणाय च आसुतथाय च नमः शूराय च भवेदिने च नमो विद्मिने च कवचिने च नमो वर्मणे च वरूथिने च नमः सुताय च सुसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो जिष्णवे च परमसाय च नमो निकङ्गणे च गुदिमते च नमस्तीक्षणे घवे च विधुने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पद्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः गोप्याय च विद्याय च नमो वीध्याय च दप्याय च नमो मेघ्याय च विद्याय च नमो वरिख्याय च वरिख्याय च नमो वाद्याय च रेख्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगमे च वसुमते च नमो गुराय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो अन्ध्रे च हनीयसे च नमो विक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोभयाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवधराय च नमः पार्ज्याय च वार्ज्याय च नमः वितरणाय च उत्तरणाय च नमः स्तीर्थाय च मूल्याय च नमः सप्रियाय च वेण्याय च नमः सिकत्याय च विवाज्याय च नमः किगुंशिलाय च शरणाय च नमः कपर्दने च पुलस्तये च नमः ऋण्याय च विद्याय च नमः विद्याय च गोष्ठ्याय च नमः स्थल्व्याय च गीज्याय च नमः हृद्याय च निवेग्याय च नमः काट्याय च गौरेष्ठाय च नमः सुप्त्याय च हरिद्याय च नमः भागुसभ्याय च निश्याय च नमो लोभ्याय च उलभ्याय च नमः उर्व्याय च सूर्व्याय च नमः वर्णाय च वर्णसदाय च नमः उद्गुरुमाणाय च आभिगृते च नमः आगिदते च प्रगिदते च नमः इकुगिद्बोधनुगिद्वचवो नमो नमो वागिरिकेभ्यो देवानागं हृदेभ्यो नमो विष्णुकेभ्यो नमो विक्षणकेभ्यो नमः आनिरहतेभ्यः द्रावयन्त सरस्वती दरिद्रनीललोहितासा प्रजानामेकां पशूनां महावीर्मारो मोचनः किञ्चनाम मदाय मा रुद्राय तवसे कवर्धिनी छयद्वीराय प्रभ्रामहे मदेहि जदा समसद्विपदे चतुर्पदे विश्वं पुष्टं ग्रामे अस्मिन्नातुरं मा जाते रुद्रशिवा तनोः शिवा स्वाहा भेगजी शिवारुद्रशिभेगजी दयानो मृडजीवसे परिणो रुद्रस्य हेतिर्भृणक्तु परित्वेघस्य दुर्मतिर्घायोः अवस्थिरामगवद्भ्यस्तनुकमीध्वस्तोकायतनयाय मृडमीधुस्तम शिवो नः सुमना भवा परमे वृक्षाय धन्यधाय कटिम्बसानाचरविनागं विवृदागहि विकिरद्रविलोहित नमस्ते अस्तु भगवजास्ते सहस्रगं हेतयोन्यमस्मिन्निव बन्धुताः सहस्राणि सहस्रसौभावस्तव हेतयः दासामीशानो भगवा प्राचीना मुखाकृतिय संजाता सहस्राणि जे रुद्रादिभूम्यामो तेखागुं सहस्रयोजने वदनवानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवादि तेखागुं सहस्रयोजने वदनवानि तन्मसि नीलगिरिवाः सिद्धिकण्ठादिवगुं रुद्रापसिताः तेखागुं सहस्रयोजने वदनवानि तन्मसि नीलगिरिवाः सिद्धिकण्ठाः सर्वा अधाक्षमातराः तेखागुं सहस्रयोजने वदनवानि तन्मसि जे विचेकुशक्विञ्जरा नीलगिरिवा विलोहिताः तेखागुं सहस्रयोजने वदनवानि तन्मसि जे भूतानामधिपतयो विशिकासः कपर्दनः तेखागुं सहस्रयोजने वदनवानि तन्मसि जे पथां पथिरक्षय एलवृदायुधः तेखागुं सहस्रयोजने वदनवानि तन्मसि जे तीर्थानि विशिकास्तानि कङ्गणः तेखागुं सहस्रयोजने वदनवानि तन्मसि जे नेकुविदन्ति पात्रे कुविदोजनानो तेखागुं सहस्रयोजने वदनवानि तन्मसि जयितावन्तस्य भूयागुससदिशो रुद्रावितस्त्रे तेखागुं सहस्रयोजने वदनवानि तन्मसि नमोस्तु रुद्रेभ्यो जे दिव्येकाम्बरिकमिकपः तेभ्यो दशप्राची दशदक्षिणा दशपतीची दशोदीची दशोद्वाः तेभ्यो नमोस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजस्सनो दष्टमेकाञ्जम्बे ददमः नमोस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेकाम्बा तेभ्यो तेभ्यो दशप्राची दशदक्षिणा दशपतीची दशोदीची दशोद्वाः तेभ्यो नमोस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजस्सनो दष्टमेकाञ्जम्बे ददमस्तु रुद्रेभ्यो जे पृथिव्यां जे कामन्नमिकपः तेभ्यो दशप्राची दशदक्षिणा दशपतीची दशोदीची दशोद्वाः तेभ्यो नमोस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजस्सनो दष्टमेकाञ्जम्बे ददमः स्वां भुवं मा वैगुं सोमूर्ते तव मनस्तनोकविवृतः प्रजावन्तः ससेमहि एकते रुद्रभागः सहस्रस्राम्बिकया तञ्जुःस्वस्वाहे खते रुद्रभागा गुस्ते वसु
अवरुद्रमदीमजुवदेवं त्र्यम्बकं माजधानो वश्य संस्कृतधानो शय्य संस्कृतधानो व्यवसाय्यातो भेकजमसि भेकजङ्गवे स्वाय गुरुकाय भेकजं मा सुगं मेघाय मेघ्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मार्बार्ग्निवन्दनां मृत्योर्मुक्षीयमामृतातो त्र्यम्बकं यजामहे सुगन्धिं परिवेदनं मार्बार्ग्निवन्दनादितो मुक्षीयमामृतः एतत्ते रुद्रावसन्तेन परो मोजवतो दीहि अवततधनवापिनाकावसः कृतिवासायुगं सन्नः शिवो दीहि जमदग्नेः कश्यपश्यत्रायुगं मानद्देवी रुद्रायुगं तन्नवस्त्रायुगं मा शिवो नामाशिषोदिस्ते पिता नमस्ते यस्तु मामानि पुंसीहि निवर्तयाम्यायुगे नाद्याय प्रदन्नाय राजश्लोकाय सुविजास्त्वाय सुवीर्याय ॐ मावरस्य भीमस्य ध्वान्तस्य धुनिशशासुवांशाभिवाच विक्षिपः स्वाहा ग्रीं हृदयेनासनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जगना सर्वं तस्नाभ्यामीशानं मन्युना महादेवमन्तः परशव्येनो ग्रन्देवं बानिष्ठनावशिष्टहनुः सिङ्गीनिघोषाभ्यं मा उग्रं मरुतोबलेन साध्यान्मुदा भविष्यकण्टकं रुद्रश्यान्तः पार्श्व्यं महादेवस्य जगत्सर्वशिवनुष्टुः पशुपतेः पुरी तदा लोमभ्यः स्वाहा तुजे स्वाहा लोहिताय स्वाहा मेरुभ्यः स्वाहा माघुषेभ्यः स्वाहा कृष्णाभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा ऋतसे स्वाहा वायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा व्यासाय स्वाहा उद्यासाय स्वाहा सुजे स्वाहा शोचसे स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निगतये स्वाहा प्रायश्चित्ते स्वाहा वेगजाय स्वाहा जमाय स्वाहा अंतकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा ओम माँ बाज समय प्रसव समय प्रियति समय प्रसिद्धि समय भीति समय क्रतु समय स्वर समय श्लोक समय श्रव समय श्रुति समय ज्योति समय स्वसमय जदने निकलवन्तां माँ प्राण समय पान समय व्यान समय सुसमय चित्तंजमादीतंजमे वाक्यमे मन समय चक्षु समय श्रोत्रंजमे दक्ष समय बलंजमे जदने निकलवन्तां माँ ओज समय सहचमात्मा समय तनु समय शर्म चमे वर्म चमेंगानि चमे स्तेनि चमे परोगुंखि समय शरीराणि चम आयुष चमे जरा चमे जदने निकलवन्तां माँ ज्येष्ठंजमाधिपत्यं चमे मन्यु चमे भाव चमे मशमे भस्मे देमा चमे महिमा चमे वरिमा चमे प्रतिमा चमे वरिखिमा चमे द्राघिमा चमे ऊर्ध्वं चमे वृद्धिश्चमे जदने निकलवन्तां मा सत्यं चमे श्रद्धा चमे जगत् चमे धनं चमे शुभं चमे महत् चमे क्रीडा चमे मोदः चमे जातं चमे जनिक्षमाणं चमे सूक्तं चमे सुकृतं चमे जदने निकलवन्तां मा ऋतं चमे वृतं चमे यक्षवं चमे नामयं चमे जीवात समय दीर्घाज्ञं चमे नमित्रं चमे भयं चमे सुखं चमे शयनं चमे सुखा चमे सुदिनं चमे जदने निकलवन्तां जन्ता चमे धर्ता चमे क्षेम चमे धृति चमे विश्वं चमे महत् चमे संवित् चमे ज्ञातं चमे सुसमे प्रसुसमे शीलं चमे लय चमे जदने निकलवन्तां संचमे मय चमे प्रियं चमे नुकाम चमे काम चमे सौमनस चमे भगत् चमे द्रविणं चमे भद्रं चमे श्रेयः चमे वसीय चमे यश चमे जदने निकलवन्तां ऊर्ध्व चमे शून्ता चमे वयः चमे रस समय घृतं चमे मधु चमे सग्धि समय सपीति समय गृहि समय विष्टि समय जयत्रं चमोद्विद्यं चमे जदने निकलवन्तां मारै चमे राय चमे पुष्टं चमे पुष्टि चमे विभु चमे प्रभु चमे पूर्णं चमे पूर्णतरं चमे कुयवं चमे सत्यं चमे नं चमे शुद्धं जदने निकलवन्तां वित्तं चमे वेद्यं चमे भूतं चमे भविष्यं चमे शुभं चमे सुपत्यं चमरुद्धं चमरुद्धिः चमे क्लप्तं चमे क्लप्ति चमे मधिः चमे सुमधिः चमे जदने निकलवन्तां बृहज चमे जवा चमे माका चमे तुला चमे मृगा चमे खलवा चमे प्रियंगवसमे नवसमे श्यामाघासमे नीवारासमे गोधूमासमे मसूरासमे जदने निकलवन्तां मास्मासमे मृतिकासमे गृहसमे पर्वतासमे शिखतासमे बाणस्पदायसमे हिरण्यं चमे यशमे श्यामं चमे लोहं चमे शीशं चमे द्रवचमे जदने निकलवन्तां अग्निसमावसमे वीरुदस्तमोक्तियस्तमे कृतपश्चासमे कृतपश्चासमे ग्राम्यासमे वसुवारण्यासमे वित्तं चमे विद्येशमे भूतं चमे भूतिशमे जदने निकलवन्तां वसुसमे वसिष्ठमे क्रमशमे शक्तिशमे तत्सम हेमशमे इत्यादमे गतिशमे जदने निकलवन्तां अग्निशमे इन्द्रशमे सोमशमे इन्द्रशमे सविता चमे इन्द्रशमे सरस्वती चमे इन्द्रशमे भूखा चमे इन्द्रशमे बृहस्पति चमे इन्द्रशमे जदने निकलवन्तां मित्रशमे इन्द्रशमे वरुणशमे इन्द्रशमे धाता चमे इन्द्रशमे त्वष्टा चमे इन्द्रशमे
मे मरुतस्मै इन्दस्मै विश्वे देव विश्वे च मे देवा विश्वे च मे देवा इन्दस्य मे जदने निखलवन्तां मा पृथिवी च मे इन्दस्य मे अन्तरिक्षं च मे इन्दस्य मे जौस्य मे इन्दस्य मे समास मे इन्दस्य मे नक्षत्राणि च मे इन्दस्य मे दिशस्य मे इन्दस्य मे जदने निखलवन्तां मा गुंसस्य मे रश्मिस्य मे दाभ्यस्य मे दिवतिस्य मे वागुस्य मे इन्द्र जामस्य मे इन्द्रवायुस्य मे मैत्रावरस्य मे अश्विनस्य मे प्रतिपस्थानस्य मे शुक्रस्य मे मंथी च मे जदने निखलवन्तां मा आग्रयणस्य मे वैश्वदेवस्य मे ध्रुवस्य मे वैश्वानस्य मे इन्द्राग्नस्य मे महावैश्वदेवस्य मे मरुतदीयास्य मे निकेवल्यस्य मे सावित्रस्य मे सारस्वतस्य मे पातुनिमतस्य मे आर्योजनस्य मे जदने निखलवन्तां मा सुषस्य मे शमसास्य मे वायुव्यानस्य मे द्रोणकलशस्य मे ग्रावाणस्य मे दिक्कमणिपुत्र मे भूतभृतमाधवनीजस्य मे वीर्यस्य मे बर्हिस्य मे वभृतस्य मे सुखाकारस्य मे जदने निखलवन्तां मा अग्निस्य मे घार्मस्य मे अर्कस्य मे सूर्यस्य मे प्राणस्य मे स्वमेधस्य मे पृथिवी च मे दितिस्य मे दिति च मे द्यौस्य मे अङ्गुलिः शुक्रयोदिशस्य मे जदने निखलवन्तां मा मृतं च मरितवस्य मे तपस्य मे संवत्सरस्य मे होरात्रे उर्वशी मे बृहद्रथन्तरे च मे जदने निखलवन्तां मा एकादश मे त्रिदश मे त्रिदश मे पंचदश मे पंचदश मे सप्तदश मे सप्तदश मे नवदश मे नवदश मे एकादश मे एकादश मे त्रयोदश मे त्रयोदश मे पंचदश मे पंचदश मे सप्तदश मे सप्तदश मे नवदश मे नवदश मे एकविंशतिः मे एकविंशतिः मे त्रयोविंशतिः मे त्रयोविंशतिः मे पंचविंशतिः मे पंचविंशतिः मे सप्तविंशतिः मे सप्तविंशतिः मे नवविंशतिः मे नवविंशतिः मे एकत्रिंशत् मे एकत्रिंशत् मे त्र्यस्त्रिंशत् मे जदने निखलवन्तां मा चतुस्रस्तमे अष्टौतमे अष्टौतमे द्वादशतमे द्वादशतमे षोडशतमे षोडशतमे विंशतिः मे चतुर्विंशतिः मे चतुर्विंशतिः मे अष्टाविंशतिः मे अष्टाविंशतिः मे द्वात्रिंशत् मे द्वात्रिंशत् मे एकत्रिंशत् मे एकत्रिंशत् मे चत्वारिंशत् मे चत्वारिंशत् मे चतुर्चत्वारिंशत् मे चतुर्चत्वारिंशत् मे अष्टाचत्वारिंशत् मे जदने निखलवन्तां मा त्रयोविंश मे त्रयोविंश मे द्वितीयार्ध मे द्वितीयाहि च मे पञ्चाविंश मे पञ्चावि च मे त्रिवत्स मे त्रिवत्सात् मे तृतीयार्ध मे तृतीयाहि च मे जदने निखलवन्तां मा अष्टवार्ष मे अष्टौहि च मोक्षाच मे वशाच मे ऋखवश्च मे बेहच मे नडवंश मे धेनुष मे जदने निखलवन्तां मा बाजाय स्वाहा वसवाय स्वाहा विजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा अर्पदे स्वाहा नेमुदाय स्वाहा मुदाय वैनुगुंसिनाय स्वाहा विनुगुंसिनान्त्याय नाय स्वाहा अन्त्याय भवनाय स्वाहा भुवनस्पते स्वाहा अधिपते स्वाहा प्रजापते स्वाहा यन्तेरान्त्राय जन्ताच जमना ऊर्जेत्वा वृष्टेत्वा प्रजानान्त्वा अधिपत्याय आयुर्जदने निखलवन्तां प्राणं जदने निखलवन्तां चक्षुर्जदने निखलवन्तां श्रोत्रं जदने निखलवन्तां वाक् जदने निखलवन्तां मनो जदने निखलवन्तां आत्मा जदने निखलवन्तां ब्रह्मा जदने निखलवन्तां ज्योतिर्जदने निखलवन्तां सर्वजदने निखलवन्तां पृष्ठं जदने निखलवन्तां जन्यो जदने निखलवन्तां स्तोमश्च जजुषरिक्ष साम च बृहच्च रथन्तरं च स्वर्देवा अगनमामृता अभूम प्रजापते हे प्रजा अभूमवे स्वाहा ओम मारुतं वाचं प्रपद्ये मनोजजु प्रपद्ये शाम प्राणं प्रपद्ये चक्षुश्रोत्रं प्रपद्ये वागोजः सहजो मे प्राणापानौ जन्मे शद्रं चक्षुको हृदयस्य मनसो वातितृणं बृहस्पतिर्मे तद्ददातु सन्नो भवतु भुवनस्य चस्पतिः भूर्भुवः स्वः कयानश्राभूदुदी सदा वृदाशकाकया सचित्यावृता कस्पा सत्योमदानामगुंष्टोम सदन्तसाधनात् दारुजैवसु अभिगुणः सतीनामविता चरित्रणं मा सतं भवाशिवदिवीगया तन्नहूत्या भगवन्दसे वृथन्नागया स्तोत्रभ्यावर इन्द्रो विश्वस्य राजति सन्नो स्तुतिपदे सञ्चतुपदे सन्नो मित्रः संवरुणः सन्नो भवत्यर्जुमा सन्न इन्दो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः भवतागुः सन्नस्तपत् सूर्यः सन्नः कलिदेवः पर्जन्यो विविरखतु आहानि सम्भवन्तु नः सुखं रात्रिः विधिधीयतां मा सन्द इन्द्राग्नि भवतामोभिः सन्न इन्दावरुणाराधव्या सन्न इन्दावगुणावादसादौ समिन्दा सोमा सुविताय संजोः सन्नो देवीरविष्टय आपो भवन्तु पीतैः संजोरविश्रवन्तु नः शोना पृथ्विनो भवानक्षरानिवेशनिच्छानः सर्वसप्रथाः आपो इष्टामयो भवस्तानौ ऊर्जे दधातु नाम हिरणाय चक्षुषे जो वः शिवतमो रसस्तस्य भाजयते हनः उषदीयं देवमातरः स्मारङ्गमामोजशिक्षयाय जन्मतापोजनेतातनाद्योः शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोगदेव शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेरि दृढैर्गुमहामृतशिमा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मामितस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मृतस्य चक्षुषा समीक्षामहे दृढैर्गुमहमा जोक्ते सन्दिशिव्या संजोक्ते सन्दिशिव्या सम्मानमस्ते हरसे शोचिके नमस्ते अस्पर्च
हि अन्योस्ते अस्मत्तवन्तो हि दया भावो अस्मद्विगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयतनवे नमस्ते भगवन्नस्तु जतः स्वसमीहसे जतो यतः समीहसे ततो नो वयं गुरु सन्नः गुरुप्रजाभ्यो वयं नः पशुभ्यः सुमित्रिया न आपोहकदया सन्तु दुर्मित्रिया तस्मै सन्तु जोस्मान् द्वेष्टिजं च वयं दिक्मः तच्चक्षुर्देव हितं पुरस्तात् सुग्रमुच्चरदावशेम सरदा सदं जीवेम सरदा सदं गुं शृणुयाम सरदा सदं प्रब्रवाम सरदा सदमदीनाः श्याम सरदा सदं भूयस्व सरदा सदा स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न तार्क्ष्यो वर्ष्णेमिः स्वस्ति नो बृहस्पति दधातु पयः पृथिव्यां पयो गदीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः पदिशा सन्तु मजिह्मा विष्णुरराटमसि विष्णोः स्तृप्तेस्तो विष्णोः शूरसि विष्णोर्ध्रुवो श्रीवैष्णवस्य विष्णुमेत्वा अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्दो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवशिमां भवोद्भवाय नमो वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कल्पविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रभुनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यो सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यो तत्पुरुषाय धीमहि महादेवाय धीमहि तन्नो रुद्रः प्रचोदयादिशानो सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवम् ओं शिवो नाम शिशोदिते पिता नमस्ते अस्तु मामाहि पुंसीः निवर्तयाम्यायुगे नाद्याय प्रजन्नाय राय श्लोकाय सुविजाय सुवीर्याय ओं विश्वानि देव सवितर्दुरितानि पराशुवाज्जद्भद्रं तन्नाशुवां द्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शांतिरोगदया शांति वनस्पतया शांति विश्वे देवाः शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेरियं सर्वेखां वा एकवेदानां गुरसो साम सर्वेखामेवेन मे वेदानां गुरसेनाभिगिञ्चति ओं शांति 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 शांतिर्भवतु सर्वारिष्ट शांतिर्भवतु ओं मनोज्योतिर्जुगतामाजस्य बृहस्पति जन्मे मन्तनो वरिष्ठं जनिकुं समिमं ददातु स्वे देवास इहमानेयं दामों प्रतिष्ठा ओं हृदयाय नमः ओं दिग्निः समिता जनानां प्रतिधेनुमिवाय मुखासम्माजवायो गव्रयामध्यानाः प्रभानवास सतेनागमसं श्रीशे स्वाहा मूर्धानन्दीयोर्धं पृथिव्या वैश्वानरमता जातमग्निं मा कविगुं सम्राजमतिञ्जनानामासन्नापातरञ्जनयन्तदेवाः ॐ शिखाय वषडो परमाणि देवरमणाचार्यां सोमस्त्वा राजामतेनानुवस्तां मावरोर्वरीयो वरुणस्ते गणोतु जयन्तन्त्वानुदेवावनन्दो भविष्यायुः ओं विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्वादो सम्भाव्यान्धमति सम्पदत्रैड्या वा भूमिजनियन् देवैः नेत्रद्रायुषो मानस्तो केतने मानायुखमानो गोखमानो अस्मै कुरीरिखा मानो वीरानुद्रभामिनो बधिः देहविखमन्तः सतमित्वा वामहि अस्त्राय फट ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमर्गवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तादिस्तुममर्गणैर्व्यापिकेटिं वसानं विश्वाद्यं विश्वन्ध्यं निखिलवैहरं पञ्चवास्त्रं त्रिनेत्रं भगवते श्रीशां सदाशिवाय नमः गीताधीश्वराय नमो यदक्षरवदविष्टं मात्राहीनं चेद्भवेत् तत्सर्वं संहितां देव प्रसीद शिवशङ्कर प्रसीद शिवशङ्कर प्रसीद शिवशङ्कर अनेन कृतेन श्री रुद्राष्टाध्यायी पाठकर्मणो श्री भवानी शंकर महारुद्र प्रियतां नाम श्रीशां सदाशिवार्पणमस्तु बोल शंकर भगवान की जय बोल हड़ा खान बाबा की जय बोल हड़ा खंडेश्वरी मैया की जय नमः पार्वती पतये हर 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 महादेव शंभो बम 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 बम।